श्रीदुर्गासप्तशती सिद्धकुञ्जिकास्तोत्रम् शिव उवाच शृणुदेवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डिजापाशुभो भवेत् न ना कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न ना सूक्तं नापि ध्यानं च ना न्यासो न च वार्जनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभे अतिगुह्यं परं देवी देवानामपि दुर्लभम् गोपनीयं प्रयत्नेन नीरीव पार्वती मारणं मोहनं अवश्यं स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिद्धे कुञ्जिका स्तोत्रमुत्तमम् अथ मंत्र ओं क्लीं चामुंडाई विचे ओ हुम हूं क्लीं जू ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ं ह्रीं क्लीं चामुण्डाय विकेज्वलहं सं फट् स्वाहा इति मन्त्रः नमस्ते रुद्ररूपिण्ये नमस्ते मधुमदिनी नमाकेठबहारिण्ये नमस्ते मैशार्दिनी, नमस्ते शुम्बहत्रै च निशुम्भासुरघातिनि जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे एङ्कारिसृष्टिरूपाय िङ्कारी प्रतिपालिका कामरूपिण्ये बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च चा, ऐकारी वरदायिनी विच्चे यदा नित्यं नमस्ते मन्त्ररूपिणी धाम् भीं धुर्जटे धुर्जटेः पत्नी वां वीं ॐं वागधीश्वरी क्रां क्रीं कालिका कालिकादेवी शां शीं शुं मे शुभं करु हुं हुं हुङ्काररूपिणे जं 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 जम्भरादिनि जम जम भ्रां भ्रीं भ्रूं भद्रे भवान्यैते नमो नमः अं कं चं टं तं पं यं चं विं दुं ं वीं हं शं धिजाग्रं धिजाग्रं त्रोटय त्रोटयधिप्तं कुरु कुरु स्वाहा पां पीं पुं पूर्णा हां खीं खुं खेचरी तथा शां शीं सुं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्य गोपितं रक्षपार्वती यस्तु कुञ्जिकाया देवी हिना सप्तशती पठेत् न तस्य जायते सिद्धीरण्ये रोदनम्रीद्रयामले गौरीतंत्रे शिवपार्वती संवादे संपूर्णं आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद